देवी त्रिपुरसुन्दरी गुरूणाधिगतार्थांश्च निरन्तरमां भजे। अत्र इदानीं विधिवाक्यस्य विधायकत्वप्रकारः कथ्यते, तत्र आरम्भणीयम्। तत्र स्वर्गकामो यजेत इत्यत्र यजिधातोः उपरितने त प्रत्यये धर्मद्वयम् अस्ति। यजेत इति अस्ति किल, यजिधातोः उपरि कश्चन प्रत्ययः यजेत इति विधिलिङ् लकारः। अवगतं वा? तिप्तस्थि सिप्तस्थ एते प्रत्ययाः तत्र लकारप्रत्ययाः भवन्ति, लट् इत्यादि प्रत्ययः तत्र विधिलिङ् प्रत्ययः वर्तते। एवम् अंशद्वयं तत्र आख्यातत्वं लिङ्त्वं च। आख्यातप्रत्ययः इति कृत्वा तिप्तस्थि सिप्तस्थ इत्यत्र तिप्पु भवति। लिङ्त्वं तत्रापि लिङ् लकारः इति कृत्वा लिङ्त्वम् इति प्रत्ययद्वयम्। प्रत्ययस्य आख्यातत्वं तत्र आख्यातत्वं सर्वलकारसाधारणम्। आख्यातत्वम् इति कश्चन अंशः वर्तते किल, सर्वत्र लकारे तिप्तस्थि इत्येव आख्यातत्वांशः इति उच्यते। आख्यातत्वं सर्वलकारसाधारणं दशसु लकारेषु वर्तते। तदवच्छेदेन लिङ् प्रत्ययः पुरुषप्रवृत्तिरूपाम् आर्थभावनां प्रतिपादयति। आख्यातप्रत्ययस्य कः अर्थः इत्युक्तौ पुरुषप्रवृत्तिः अर्थः। पुरुषप्रवृत्तिः नाम पुरुषप्रयत्नः। गच्छति लट्लकारेपि अयमेव आख्यातत्व तदेव तदवच्छेदेन नाम आख्यातत्वावच्छेदेन आख्यातत्वेन रूपेण इत्यर्थः। आख्यातत्वेन रूपेण आख्यातम् इति दृष्ट्या कः अर्थः? पुरुषप्रवृत्तिः प्रयत्नः अर्थः। प्रयत्नः नाम आत्मनिष्ठः गुणविशेषः। आत्मनिष्ठः गुणविशेषः प्रयत्नशब्देन अत्र उच्यते। पश्यतु, ज्ञानम् इच्छा कृतिः चेष्टा इति रीतिः। सर्वत्र किञ्चित् कर्तव्यं चेत् ज्ञानम् इच्छा कृतिः चेष्टा इति क्रमेण भवति। पश्यतु, किञ्चित् लेखनीयम् इति चिन्तयामि। लेखनं नाम किम् इति मया आदौ ज्ञातव्यं, तेनैव अहं लेखितुं शक्नोमि। अस्तु, लेखनं नाम किम् इति ज्ञायते चेत् अवश्यं लिखामि वा? न, लेखनीयम् इति इच्छया भवितव्यं। लेखनीयमिति ज्ञानमस्ति, झटिति लेखने न प्रवृत्तिः। लेखने इच्छा भवति आदौ। लेखने आदौ इच्छा भवति। लेखने इच्छानन्तरं किं भवति? लेखनं भवति। अवगतं वा? लेखनम् इति क्रिया उत्पद्यते इति चिन्तयतु। तत्र केन क्रमेण सा क्रिया उत्पद्यते इति वयं क्रमेण विचारयामः। लेखनक्रिया अत्र डिस्टर्बेन्स् अस्ति किल, अस्तु किं कुर्मः, अन्या गतिर्नास्ति। लेखनक्रिया किं वक्तव्यं वा? मास्तु, कृत्वा अनन्तरं वदति चेत् वदतु। न डिस्टर्बेन्स् जायते, अत्र दृश्यते। तत्र वदतु, अत्र इतः एव वदतु। अहं स्क्रीन् तु आफ् करोमि। इदानीं श्रूयतां। लेखने इच्छा वर्तते चेत्, लेखने ज्ञानमस्ति चेत् झटिति लेखने प्रवृत्तिः न जायते। लेखने इच्छा अपेक्षिता। सम्यक् सम्यक् आह्वानं कुरु। क्लास நடக்குதா? ஒரு 10 நிமிஷம் 15 நிமிஷம் கழிச்சு क्लास நடக்குது। अस्तु, एवं क्रमः अस्ति। मया किम् उक्तं? ज्ञानम् इच्छा कृतिः प्रयत्नः इति खलु उक्तं। लेखनज्ञानम् आगतं चेत् झटिति लेखने प्रवृत्तिः न जायते। ज्ञानानन्तरम् इच्छा भवति। भवानपि जानाति, सर्वे जानीमः खलु कथं लेखनीयमिति। किन्तु लेखने इच्छा यदा आगच्छति तदानीमेव लिखति कश्चन।
अस्तु इच्छा आगच्छति चेत् झटिति लिखति इति भवतु मध्ये प्रयत्नः किमर्थं कश्चन इच्छति झटिति लिखति प्रयत्नः किमर्थम् इति कश्चन प्रश्नः कर्तव्यः प्रयत्नेनैव लेखनं भवति वा तदेव प्रयत्नः इति कश्चन गुणः ज्ञानानन्तरम् इच्छानन्तरं स्वीकर्तव्यो वा न वा इच्छया प्रवृत्तिः जायते इच्छया प्रयत्नपूर्वकं प्रवृत्तिः जायते इति किमर्थं नाम कञ्चन विषयं जानाति तद्विषये इच्छा वर्तते तद्विषयं करोति किमर्थं तद्विषये प्रयत्नं कृत्वा अनन्तरं करोति इति वक्तव्यम् इति चेत् इदम् अन्यत्र कुत्र क्लेशः वर्तते इति एकं स्थलं वदामि कश्चन वातरोगेण पीडितः इति चिन्तयामः वातरोगः वर्तते वातरोगः इति ज्ञायते खलु प्रसिद्धं लोके वातरोगः इति इदानीं तस्य हस्तः एवमेव भवति एकत्र स्टन् भवति अतः कदाचित् एवं इति वातरोगेण हस्तः बद्धो भवति तस्य निकटे उच्यते तस्य निकटे कश्चन अभ्यासं करोति वातरोगिणः कृते हस्तस्य चेष्टासम्पादनार्थम् अभ्यासं कश्चन ददाति इति चिन्तयामः सः वदति अत्र स्पृश शनैः आगत्य हस्तेन एतत् पुस्तकं स्पृश इति वदति सः वदति अहमपि जानामि किल स्पृष्टव्यमिति किन्तु न शक्नोमि किल इति वदति तदानीं सः वदति यः अभ्यासं ददाति सः वदति न स्पृष्टव्यमिति ज्ञानेन न पर्याप्तम् इच्छया आनय हस्तम् इति वदति न अहम् इच्छामि किल इति वदति इच्छामात्रेण कार्यं न सिद्ध्यति प्रयत्नं कुरु इति वदति इच्छामात्रेण कार्यं न सिद्ध्यति प्रयत्नं कुरु इति वदति अवगतं वा सः तदानीं वदति अहं प्रयत्नमपि करोमि किन्तु मम हस्तः न चलति इति वदति अवगतं वा तर्हि इच्छानन्तरं चेष्टायाः पूर्वं च मध्ये प्रयत्नः इति कश्चन आत्मगुणः वर्तते इति वयम् अवगन्तुं शक्नुमः एतादृशसन्दर्भेषु तर्हि सर्वत्रापि इच्छामात्रेण कार्यं न सिद्ध्यति प्रयत्नः अपि अस्ति चेदेव सिद्ध्यति बहु इच्छामः वयम् इदानीमेव तत् पठनीयम् एतत् पठनीयं तत्र बहु इच्छामः सर्वं सिद्ध्यति वा प्रयत्नः यावत् आगच्छति तदनन्तरमेव खलु कार्याणि सिद्ध्यन्ति इति कृत्वा ज्ञानानन्तरम् इच्छानन्तरं चेष्टायाः च मध्ये प्रयत्नः इति कश्चन आत्मगुणः वर्तते सः प्रयत्नाख्यः आत्मगुणः एव भावना इति शब्देन मीमांसायाम् आर्थीभावना इति शब्देन मीमांसायां व्यवह्रियते आर्थीभावना सर्वत्रापि शाब्दिभावना इति अस्ति आर्थीभावना इति दशसु लकारेषु प्रत्ययांशेन इयम् आर्थीभावना ज्ञायते अवगतं वा प्रत्ययस्य दशसु अपि लकारेषु धातोः उपरितने प्रत्यये अवगतं वा दशसु अपि लकारेषु धातोः अनन्तरं यः प्रत्ययः वर्तते गच्छति गच्छ इत्यंशः धातुः अनन्तरं ति इति अस्ति गमनानुकूलकृतिः इत्यर्थः प्रयत्नः अर्थः गमनानुकूलकृति शब्देनापि उच्यते गमनानुकूला भावना गमनानुकूलप्रयत्नः व्यापारशब्देन उच्यते व्यापारः कृतिः क्रिया कदाचित् क्रिया इति शब्देनापि उच्यते गमनानुकूलक्रिया गमनानुकूलभावना भावनाशब्देन अत्र अस्मिन् शास्त्रे प्रायेण भावना इति शब्देन अयं प्रयत्नः यः च ज्ञान इच्छानन्तरं चेष्टायाः प्राक् च वर्तते सः आत्मगुणः प्रयत्नः इति उच्यते अवगतं वा अस्तु इदानीं तदेव अत्र वक्तव्यं तत्र आख्यातत्वं सर्वलकारसाधारणं तदवच्छेदेन लिङ् प्रत्ययः पुरुषप्रवृत्तिरूपाम् आर्थभावनां प्रतिपादयति सा च आर्थभावना किं केन कथम् इति अंशत्रय विशिष्टा आर्थीभावनायाः कुत्र प्रयत्नं करोति प्रयत्नेन किं साधयति केन प्रयत्नेन नाम प्रयत्नेन केन कीदृशप्रयत्नेन प्रयत्नः नाम किं विषये प्रयत्नः इति भवति किल गमने प्रयत्नः एवं रीत्या गमने प्रयत्नेन किं साधयति एवमस्ति पश्यतु स्वर्गकामः यजेत
अथवा ओदनकामः पचति इति चिन्तयतु। ओदनकामः, ओदनं नाम किम्? अन्नम्। ओदनकामः पचति इति चिन्तयामः चेत् पाकेन ओदनं साधयति। पश्यतु, प्रयत्नविषयः पाके, प्रयत्नस्य विषयः भवति पाकः, अवगतं वा? पाकः एव ओदनस्य साधनं। तर्हि पाकानुकूलभावनया अथवा पाकानुकूलप्रयत्नेन किं साधयति? ओदनं साधयति। तर्हि ओदनं भवति साध्यं, धात्वर्थः साधनं, पाकः साधनम् इति कर्तव्यतायाम् अन्यत् सर्वं पाकस्य यद्यद् अङ्गं तत्सर्वं भवति। तत् अधिश्रयणाद्यधश्रयणान्तः व्यापारसमूहः इति उच्यते। किमिति? अधिश्रयणाद्यधश्रयणान्तः। अधिश्रयणं नाम तत्र ज्वालायां पात्रस्य स्थापनम्, अनन्तरं जलस्य क्वाथः सम्पद्यते, मध्ये तण्डुलानां प्रक्षालनं कृत्वा क्वथितजले तस्य योजनं, मध्ये ज्वाला न्यूना चेत् फूकारः, एवं ज्वालायाः अभिवृद्ध्यर्थम्, एवं रीत्या यद्यत् सर्वं अङ्गं, पाकस्य अङ्गं तत्सर्वमपि इति कर्तव्यता इति उच्यते। साध्यम् ओदनः, साधनं पाकः, अनन्तरम् इति कर्तव्यता इत्युक्तौ अधिश्रयणाद्यधश्रयणान्तः व्यापारसमूहः इति साध्यं साधनम् इति कर्तव्यता इति अंशत्रयं। किं भावयेत् ओदनं? केन? पाकेन। कथम्? अधिश्रयणादि उपकृतपाकेन। अधिश्रयणादि उपकारः पाकस्य इति कर्तव्यं। कथं भावेन अन्वयं प्राप्नोति? एवं रीत्या तत्र निरूपणं वर्तते। इदानीं पङ्क्तिं पठामः। तत्र आख्यातत्वं सर्वलकारसाधारणं तदवच्छेदेन लिङ् प्रत्ययः पुरुषप्रवृत्तिरूपाम् आर्थभावनां प्रतिपादयति। सा च आर्थभावना किं, केन, कथं? तदेव मया उक्तं। किं नाम साध्यं, किं साध्यं, केन साधनं, पाकेन, कथम् अधिश्रयणाद्यधश्रयण व्यापार सहकृतेन इति अंशत्रय विशिष्टा। तथा हि, पश्यतु, तथा हि इति यागे दृष्टान्तं प्रदर्शयति। यजेत इत्यत्र प्रथमं प्रत्ययेन नाम यजेत इत्यत्र ता इति प्रत्ययेन भावयेत् इति प्रतीयते। भावयेत् इति भावना अत्र ज्ञायते। सुबन्ताभिहितानां सर्वेषां कारकाणां तिङन्तार्थक्रियान्वयनियमे सति तिङन्तार्थस्य प्राधान्यात् आदौ भावना एव बुद्धौ आगच्छति इत्यर्थः। एतदर्थं मया शाब्दबोधः इत्यत्र किं, कथं शाब्दबोधः कार्यं करोति इति आरब्धमासीत्। सुप्रत्ययान्ताः शब्दाः भवन्ति, तिङ्प्रत्ययाश्च शब्दाः प्रत्ययान्ताश्च शब्दाः भवन्ति। तत्र सुप्रत्ययान्तानां सुबन्ताभिहितानां सर्वेषां कारक इति संज्ञा वर्तते। कारकपदानि, कारकाणां क्रियान्वयः इति नियमः वर्तते। पश्यतु, रामः शकटेन ग्रामं गच्छति इति वदामः। गच्छति इत्यनुक्त्वा रामः ग्रामम् इति वदामि चेत् वाक्ये पूर्णता अवगम्यते वा? न अवगम्यते। रामः ग्रामं किम्? आगच्छति वा, गच्छति वा, पश्यति वा, किमपि कर्तुं शक्यते किल? ग्रामं स्मरति वा, किमपि भवति। रामः पद्भ्याम्, इदानीं न, रामः ग्रामम् इति उक्तवान्, वाक्ये पूर्णत्वं न अनुभूयते। रामः शकटेन इति वदामि, रामशकटेन किं न ज्ञायते। शकटेन ग्रामं न, किन्तु एतद्विना रामः गच्छति। पश्यतु, इदानीं कश्चन बोधः जायते। अनन्तरं ग्रामं गच्छति इति वदामि, कः इति प्रश्नः भवति, किन्तु वाक्यं पूर्णम् अवगम्यते। वाक्यस्य पूर्णता अनुभूयते वा न वा? ग्रामं गच्छति इत्यत्र रामः गच्छति इति वा ग्रामं गच्छति, कः इति कश्चन प्रश्नः भवति। किन्तु रामो ग्रामम्
इति वाक्यद्वयश्रवणे यादृशपूर्णत्वं न अनुभूतं तद्वत् अत्र नास्ति। ग्रामं गच्छति इत्यत्र अंशेन काचन पूर्णता अनुभूयते। अवगतं किल? शकटेन गच्छति, कः इति आकाङ्क्षा भवति, कश्चन इति अवगन्तुं शक्यते, किन्तु रामः शकटेन इत्युक्तौ किम् इत्येव न अवगम्यते। एवं रीत्या किमर्थम् इदम् इत्युक्तौ कारकाणां सर्वेषां क्रियायाम् अन्वयनियमः वर्तते, तदेव अत्र उच्यते। सुबन्ताभिहित तथा च वाक्ये तिङन्तस्य शब्दस्य यः अर्थः तत्रापि तिङ् प्रत्ययस्य यः अर्थः भावना, सा भावना एव प्रधानभूता वर्तते वाक्ये। सर्वेषाम् इतरेषां कारकाणां तत्रैव अन्वयः। पश्यतु, ग्रामकर्मक भावना, शकटकरणक रामकर्तृक गमनानुकूला भावना इति अत्र भावनायामेव सर्वस्य अन्वयः भवति इति कृत्वा एवं काचन प्रणाली आनीता वर्तते। अयं शाब्दबोधः इति उच्यते। शाब्दबोधविषये तद् अनन्तरं तद् वीडियो मया यदुक्तं तद् पश्यन्तु। छात्राणां मुख्यम् इति बुद्ध्या एव तत् कृतवान्। अस्तु, सुबन्ताभिहितानां सर्वेषां कारकाणां तिङन्तार्थक्रियान्वयनियमे सति तिङन्तार्थस्य प्राधान्यात् तत्र च प्रकृत्यर्थापेक्षया प्रत्ययार्थस्य प्राधान्यात्। सर्वत्र प्रकृतिप्रत्ययोः मध्ये प्रकृतिप्रत्ययौ सहार्थं ब्रूतः, तयोस्तु प्रत्ययः प्राधान्येन इति कश्चन नियमः वर्तते। प्रकृत्यर्थापेक्षया प्रत्ययार्थस्य प्राधान्यात्। पश्यतु, यजेत इत्यत्र यज् धातुः प्रकृतिः, ता इति प्रत्ययः। प्रथमं प्रत्ययार्थभावनायाः उपस्थितिः युक्ता, ततश्च प्रत्ययार्थः प्रधानभूतः इति कृत्वा भावनायाः उपस्थितिः युक्ता। ततः करोति समानार्थक भावयतेः, भावना इति शब्दस्य भावना शब्दस्य करोति समानार्थकत्वं वर्तते। किं करोति, केन करोति, कथं करोति इत्यपि पर्यायेन विवरणं कर्तुं शक्यते। करोति समानार्थक भावयतेः भावयति, उत्पादयति, करोति, केन करोति इत्यादि प्रश्नाः भवन्ति। अतः किं भावयति इति कर्माकाङ्क्षायां भिन्नपदोपात्तोऽपि स्वर्गः भाव्यत्वेन अन्वयति। स्वर्गकामो यजेत इति वाक्यं स्वीकृत्य चिन्तयामः। भाव्यं किं भावयेत्, स्वर्गं भावयेत्, स्वर्गः भाव्यत्वेन अन्वयति। भाव्यं स्वर्गः। किमर्थं यागः भाव्यं न? किं भावयेत्, यागं यजेत स्वर्गकामः इति अस्ति। भावना यस्मिन् पदे वर्तते, यजेत इति पदे, तस्मिन्नेव पदे धात्वर्थः यजि धात्वर्थः यागः वर्तते किल? यजि धात्वर्थः यागः। भावना समानपदे सह यागः वर्तते। यागः किमर्थं भाव्यम् इति न अन्वयति? कुतः? भिन्नपदो अन्यत् पदं स्वर्गः इति, स्वर्गकामः इति, स्वर्गकामपदेन उपात्तः स्वर्गः किमर्थं भाव्यं? समानपदे एव यागः वर्तते किल? तं यागं भाव्यत्वेन अस्वीकृत्य स्वर्गम् अन्यपदे विद्यमान अन्यपदस्य यः अर्थः स्वर्गः इति तद् भाव्यत्वेन किमर्थं स्वीक्रियते इति कश्चन प्रश्नः इदानीम् उत्थाप्यते। तत्र पश्यतु, किं भावयेत् इति कर्माकाङ्क्षायां भिन्नपदोपात्तोऽपि स्वर्गः भाव्यत्वेन अन्वयति। भाव्यत्वेन नाम कर्मत्वेन इति अर्थः, साध्यत्वेन इति यावत्। भाव्यं कर्म साध्यं सर्वं समानपदं, समानार्थकपदं। न तु समानपदोपात्तः अपि धात्वर्थः यागः भाव्यत्वेन अन्वयति। समानपदोपात्तः यागः सः भाव्यत्वेन अन्वयति। कुतः उच्यते? दुःखात्मकस्य यागस्य ईप्सिततमत्वरूप कर्मत्व अयोगात्। यागः दुःखात्मकः, दुःखात्मकः नाम दुःखरूपः इत्यर्थः। यागः कर्तव्यश्चेत् सुखं भवति वा यागकरणेन? न। यागं कृत्वा जन्मान्तरे स्वर्गः भवति। यागकरणकाले तु सुखं न भवति किल? बहु दुःखेनैव कर्तव्यं। धनव्ययः, शरीरश्रमः बहु अस्ति। अतः दुःखात्मकस्य यागस्य ईप्सिततमत्वं, कर्मत्वं नाम कर्तुरीप्सिततमं खलु कर्म, ईप्सिततमत्वरूप भाव्यत्व कर्मत्व अयोग्यत्वात् स्वर्गस्य तु अन्वयः युज्यते। कुतः? आनन्दात्मकत्वेन। स्वर्गः नाम आनन्दरूपः। अतः ईप्सिततमतया
कर्मत्वेनान्वय योग्यता वर्तते तथा ततश्च योग्यतानुसारं भाव्याकांक्षायां स्वर्गः भाव्यत्वेन अन्यते ततश्च स्वर्गं भावयेत् इति बोधो भवति स्वर्गकामो यजेत इत्यत्र स्वर्गं भावयेत् केन ततः केन इति करणाकांक्षायां समानपदोपात्तः यागः करणत्वेन अन्वेति यागेन स्वर्गं भावयेत् इति यागेन स्वर्गं कुर्यात् ततः कथं यागेन स्वर्गं कुर्यात् इति कथं भावाकांक्षायाम् अग्नि अन्वाधान यागे यानि यानि अङ्गानि यथा पाके यानि अङ्गानि सर्वाणि अधिश्रयणादि अधश्रयणान्तः व्यापारः तद्वत् कथम् इति आकाङ्क्षायां प्रणयनं किमस्ति अग्नि अन्वाधान अवहननादिजन्य पुरोडाशः कर्तव्यश्चेत् विरिहिः तत्र तुषविमोकः तदर्थम् अवहननं सर्वम् अन्वेति अवहननादिजन्य दृष्टोपकारेण इमानि दृष्टोपकारकाणि अङ्गानि प्रयाजादिजनित अदृष्ट उपकारसहितेन प्रयाजानुयाजादियागः अदृष्टधया आरादुपकारकाः इति अस्माभिः पठितं तेन प्रयाजादिजनित अदृष्ट उपकारसहितेन यागेन स्वर्गं कुर्यात् इति अग्न्यन्वाधान प्रयाजादिकम् अङ्गजातम् अङ्गसमूहः इति कर्तव्यतात्वेन अन्वेति इति कर्तव्यतात्वं नाम कथं भावाकांक्षा पूरकत्वं कथम् इति आकांक्षायां पूरकतया यद्यदागच्छति तत्सर्वम् इति कर्तव्यता इति उच्यते यथा मया उक्ते उदाहरणे आगच्छति पश्यति ओदनकामः पचेत् इत्यत्र लिङ्गा भावना प्रतीयते किं भावयेत् इत्याकांक्षायां ओदनः भाव्यत्वेन अन्वेति केन इत्याकांक्षायां पाकेन इति लभ्यते कथम् इत्याकांक्षायां तृणहूत्कारादिसहितेन तदेव हूत्कारः अधिश्रयणादि अधश्रयण सर्वम् आदिशब्देन सर्वं स्वीकर्तव्यं ततश्च तृणहूत्काराद्युपकृतेन पाकेन ओदनं भावयेदिति वाक्यार्थः सम्पद्यते तद्वत् वेदेपि बोध्यम् इति आर्थीभावनाविषये अद्य अस्माभिः पठितं श्वः शाब्दीभावनाविषये पठामः अत्र वयं समापयामः सूर्यनारायणं वन्दे देवीं त्रिपुरसुन्दरीं गुरुमधिगतार्थमश्च निरन्तरमां वन्दे